ओम आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जाहिरण्येन सवितारतेने देवो यापि भुवना विपश्यन्नग्निं द्युतिं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं येषामीशे पशुपतिः पशूनां चतुष्पदामुदच्च निपदां निष्कृतोऽयं रायस्पोषा यजमानस्य सन्दुः ओम अधिदेवता प्रत्यधिदेवता सहिता भगवते सूर्यनारायण स्वामिने स्वाहा। ओम आसत्येन यशसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जाहिरण्येन सवितारतेन देवो याति भुवना विपश्यन् अग्निं द्युतिं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं येषामीशे पशुपतिः पशूनां चतुष्पदां मुदच्च निपदां निष्कृतोऽयं जायस्पोषा यजमानस्य सन्दुः ओम अधिदेवता प्रत्यधिदेवता सहिता भगवते सूर्यनारायण स्वामिने स्वाहा। ओम आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जाहिरण्येन सवितारतेन देवो याति भुवना विपश्यन् अग्निं द्युतिं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं येषामीशे पशुपतिः पशूनां चतुष्पदामुदच्च निपदां निष्कृतोऽयं जायस्पोषा यजमानस्य सन्दुः ओम अधिदेवता प्रत्यधिदेवता सहिता भगवते सूर्यनारायण स्वामिने स्वाहा। ओम आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जाहिरण्येन सवितारतेन देवो याति भुवना विपश्यन् अग्निं द्युतिं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं येषामीशे पशुपतिः पशूनां चतुष्पदामुदच्च निपदां निष्कृतोऽयं जायस्पोषा यजमानस्य सन्दुः ओम अधिदेवता प्रत्यधिदेवता सहिता भगवते सूर्यनारायण स्वामिने स्वाहा। ओम आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जाहिरण्येन सवितारतेन देवो याति भुवना विपश्यन् अग्निं द्युतिं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं येषामीशे पशुपतिः पशूनां चतुष्पदामुदच्च निपदां निष्कृतोऽयं जायस्पोषा यजमानस्य सन्दुः ओम अधिदेवता प्रत्यधिदेवता सहिता भगवते सूर्यनारायण स्वामिने स्वाहा। आदित्याय इदं नमः।